भविष्यपुराणम् उत्तरपर्व 50+100तमोऽध्यायः। वृषदानविधिवर्णनम्। युधिष्ठिरोवाच युष्मद्वाक्यामृतमिदं ह्यहं शृण्वन् जनार्दन न तृप्तिमधिगच्छामि जातं कौतूहलं हि मे। गोपते किल गोविन्दस्त्रिषु लोकेषु विश्रुतः गोवृषस्य प्रदानेन त्रैलोक्यमभिनन्दति। तस्मात् गोवृषकल्पस्य विधानं कथयाच्युत। श्रीकृष्णोवाच वृषदानफलं पुण्यं शृणुष्व कथयामि ते। पवित्रं पावनं चैव सर्वदानोत्तमं तथा। दशधेनो समो नड्वानेकश्चैव धुरन्धरः दशधेनुप्रदानाद्धि स एवैको विशिष्यते। वोढा च चारो पृष्टाङ्गो ह्यरोगपाण्डुनन्दन युवा भद्र सुशीलश्च सर्वदोषविवर्जितः। धुरन्धर स्थापयते एक एव कुलं महत् त्रात भवति संसारान् नात्र कार्याविचारणा। अलङ्कृत्य वृषं शान्तं पुण्येह्नि समोपस्थिते रौप्यलाड्गूलसंयुक्तं ब्राह्मणाय निवेदयेत्। मन्त्रेणानेन राजेन्द्र तं शृणुष्व वदामि ते। धर्मस्त्वं वृषरूपेण जगदानन्दकारक अष्टमूर्तेरधिष्ठानं मतः पाहि सनातन। दत्वैवं दक्षिणायुक्तं प्रणिपत्य विसर्जयेत्। सप्तजन्म कृतं पापं वाङ्मनः कायकर्मजं तत्सर्वं विलयं याति गोदानसुकृतेन च। यानं वृषभसंयुक्तं दीप्यमानं सुशोभितम् आरुह्य कामगं दिव्यं स्वर्लोकमधिरोहति। यावन्ति तस्य रोमाणि गोवृषस्य महीपते तावद्वर्षसहस्राणि गवां लोके महीयते। गोलोकादवतीर्णस्तो इह लोके द्विजोत्तमः यज्ञयाजी महातेजाः सर्वब्राह्मणपूजितः। तवोक्तं वै महाराज कस्य ध्येयो वृषोत्तमः तदप्यहं ते वक्ष्यामि पात्रं त्राणप्रदं नृणाम्। येषां सदा वै श्रुतिपूर्णकर्णां जितेन्द्रिया प्राणिवधे निवृत्ताः प्रतिग्रहे संकुचिता गृहस्था ते ब्राह्मणास्तारयितुं समर्थाः। गात्रे दृढं भारसहं सुपुष्टं शृङ्गङ्गिनं सर्वगुणोपपन्नं सुशृङ्गिणं सर्वगुणोपपन्नम्। दत्वर्षभं गोदशकेन तुल्यं सत्यं भवन्ति भुवि तत्फलभागिनस्ते। सत्यं भवन्ति भुवि तत्फलभागिनस्ते।
इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे वृषदानविधिवर्णनं नाम 50 उत्तरशततमोऽध्यायः।